महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा। वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं
शरीरम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्युम् नमाम्यहम् स्वाहा। उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम् स्वाहा। वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्योर्मृत्युम् नमाम्यहम्।